अस्माकं तु विशिष्टाये, अस्माकं तु विशिष्टाये, तान्निबोधद्विजोत्तमा नायका मम सैन्यस्य, नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते, संज्ञार्थं तान् ब्रवीमि ते अस्माकं तु विशिष्टाये तान्निबोधद्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते अस्माकं तु विशिष्टाये तान्निबोधद्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च, भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः, कृपश्च समितिञ्जयः अश्वत्थामाविकर्णश्च, अश्वत्थामाविकर्णश्च सौमदत्तिस्तथैव च, सौमदत्तिस्तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामाविकर्णश्च सौमदत्तिस्तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामाविकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः, अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः, मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः, नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः, सर्वे युद्धविशारदाः अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः